उद्दण्डताण्डवश्चण्ड ऊर्ध्वताण्डवपण्डितः सव्यताण्डवसम्पन्नो महाताण्डववैभवः ब्रह्माण्डताण्डविस्फोटमहाप्रलयताण्डवः महोग्रताण्डवाभिज्ञः परिभ्रमणताण्डवः नन्दिनाट्यप्रियो नन्दीनटेशो नटवेषभृत् कालिकानाट्यरसिको निशानटननिश्चलः भृङ्गिनाट्यदण्डताण्डवश्चण्ड ऊर्ध्वताण्डवपण्डितः सव्यताण्डवसम्पन्नो महाताण्डववैभवः ब्रह्माण्डताण्डविस्फोटमहाप्रलयताण्डवः महोग्रताण्डवाभिज्ञः परिभ्रमणताण्डवः नन्दिनाट्यप्रियो नन्दीनटेशो नटवेषभृत् कालिकानाट्यरसिको निशानटननिश्चलः भृङ्गिनाट्यदण्डताण्डवश्चण्ड ऊर्ध्वताण्डवपण्डितः सव्यताण्डवसम्पन्नो महाताण्डववैभवः ब्रह्माण्डताण्डविस्फोटमहाप्रलयताण्डवः महोग्रताण्डवाभिज्ञः परिभ्रमणताण्डवः नन्दिनाट्यप्रियो नन्दीनटेशो नटवेषभृत् कालिकानाट्यरसिको निशानटननिश्चलः भृङ्गिनाट्यदण्डताण्डवश्चण्ड ऊर्ध्वताण्डवपण्डितः सव्यताण्डवसम्पन्नो महाताण्डववैभवः ब्रह्माण्डताण्डविस्फोटमहाप्रलयताण्डवः महोग्रताण्डवाभिज्ञः परिभ्रमणताण्डवः नन्दिनाट्यप्रियो नन्दीनटेशो नटवेषभृत् कालिकानाट्यरसिको निशानटननिश्चलः भृङ्गिनाट्यदण्डताण्डवश्चण्ड ऊर्ध्वताण्डवपण्डितः सव्यताण्डवसम्पन्नो महाताण्डववैभवः ब्रह्माण्डताण्डविस्फोटमहाप्रलयताण्डवः